सहस्रशासनका वाच्यर्वा प्रणतमस्वा सविनावजागं से वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रवधनाय नमः सर्वभूतगमनाय नमो महाननाय नमः दधिस्नानं समर्पयामि दधिस्नानानन्तरं नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपदये अंबिकापदये उमापदये पशुपतये नमो नमः दधिस्नानानन्तरम् आद्यस्नानं महापुष्टमयदानं वयसवर्णा उदिवमतः तस्मारङ्गमागो शिक्षायन्द्रा आपो जनयदानः परमेश्वराय नमः ज्योतिस्नानं समर्पयामि तदाचमनीयं समर्पयामि आद्यो शुक्रवसि तेजोजे घृतमस्योनिर्घृते श्रुतो घृतमवस्यधाम अनुस्पृधमावह आधयस्व स्वाहा कृतं व्रतभवस्य हव्यं शुक्रमसज्योतिरसतेजोतिदेवोऽवस्य विदोत्पनात्मच्छिद्रेण सूर्यस्य रश्मिभिः अघोरेभ्यो घोरेभ्यो घोरघोरनेभ्यः सर्वेभ्यः सर्वजन्मेभ्यो नमस्ते अस्तु वज्ररूपेभ्यः आपो इष्टमंगलं देववदनः उदिवमतः विश्वधर्ममापो आपो जनयदा अचनः पुण्य आपो जनयदा अचनः परमेश्वराय नमः उद्योतकस्नानं समर्पयामि दार्मिणीं समर्पयामि मातार्तायते मधुक्षिरन्ति सिन्धवः माध्वेन सन्तोषधेः मधनक्तमजोधमधुवत्वार्थिवगण्यतः मधज्ञौरस्तनः पिता मधमान्नो वनस्पतिर्मधमागमस्तु सूर्यः माध्वीर्गावो भवन्तु नः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ओम आप्याय ओम आपोष्टामदानं सुवादनः उद्वीरो मातरः गत्वा रङ्गमावो शिक्षाय विद्मदा आपो जनयदानः परमेश्वराय नमः उद्योतकस्नानं समर्पयामि सदा जाजनीयं समर्पयामि स्नानानन्तरं भगवतकस्नानं स्वादरिन्द्राय धवेन्द्रनाम्ने स्वादरिमित्राय वरुणाय वायवे बृहस्पते मदमागं वदाभ्यः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपदये अंबिकापदये उमापदये पशुपतये नमो नमः शर्करया स्नापयामि शर्करस्नानानन्तरं फलोदकस्नानम् ओमापो इष्टामदानं समादरः उदिवमतः तस्मारङ्गमागो शिक्षाय विद्मदा आपो जनयदानः परमेश्वराय नमः शुद्धोदकस्नानं समर्पयामि पुष्पावते प्रसोवते फलनेरफला उदा पुष्पा इव सजत्वरेर्वेरुधः पारयिष्णवः बृहस्पति प्रसोदास्थानोमन्यन्नपुंहसः फलं मनोरथमलं पुत्रपौत्रप्रवर्धनं यस्मात् तस्मात् नन्देश्यातः शान्तिं प्रयच्छ मे संचमे मयश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्तात् मे भक्तात् मे क्षेमश्च मे धृतिश्च मे विश्वश्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे शीरञ्च मे लयश्च मे अर्धञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सोषा च मे सुधनञ्च मे शान्तिः